CIET NCERT द्वारा प्रस्तुतम् अस्ति अष्टकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। नमो नमः। पृष्ठसङ्ख्या 67 परिशिष्टं द्वितीयं शब्दरूपाणि। पृष्ठस्य दक्षिणतः एकं स्कैनर् अस्ति। एतस्य पाठस्य अधिकाधिकं ज्ञानाय स्कैन् कर्तुं शक्नुवन्ति। इकारान्त नपुंसकलिङ्गः दधिशब्दः। विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा विभक्तिः दधि दधिनी दधीनि। द्वितीया विभक्ति दधि दधिनी दधीनि। तृतीया विभक्ति दध्ना दधिभ्यां दधिभिः। चतुर्थी विभक्ति दध्ने दधिभ्यां दधिभ्यः। पंचमी विभक्ति दध्नः दधिभ्यां दधिभ्यः। षष्ठी विभक्ति दध्नः दध्नोः दध्नां। सप्तमी एकवचने रूपद्वयं भवति। दध्नि दधनि। पुनः दध्नोः दधिषु। संबोधनेपि एकवचने रूपद्वयं भवति। हे दधि हे दधे। द्विवचने हे दधिनी। बहुवचने हे दधीनि। इकारान्तः नपुंसकलिङ्गः वारीशब्दः। विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा वारि वारिणी वारीणि। द्वितीया वारि वारिणी वारीणि। तृतीया वारिणा वारिभ्यां वारिभिः। चतुर्थी वारिणे वारिभ्यां वारिभ्यः। पंचमी वारिणः वारिभ्यां वारिभ्यः। षष्ठी वारिणः वारिणोः वारीणां। सप्तमी वारिणि वारिणोः वारिषु। संबोधनम् एकवचने रूपद्वयं भवति। हे वारि हे वारे द्विवचनं। हे वारिणि बहुवचनं। हे वारीणि। उकारान्त नपुंसकलिङ्गः मधुशब्दः। विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा मधु मधुनी मधूनि। द्वितीया मधु मधुनी मधूनि। तृतीया मधुना मधुभ्यां मधुभिः। चतुर्थी मधुने मधुभ्यां मधुभ्यः। पंचमी मधुनः मधुभ्यां मधुभ्यः। षष्ठी मधुनः मधुनोः मधूनां। सप्तमी मधुनि मधुनोः मधुषु। संबोधनम् एकवचने रूपद्वयं भवति। हे मधु हे मधो। द्विवचनं हे मधुनी। बहुवचनं हे मधूनि। अत्र पश्यन्तु मधुशब्दरूपस्य पृष्ठभागे द्वे छात्रे स्तः। वामभागे एका बालिका हस्ते पुस्तकं नीत्वा दक्षिणभागे कश्चन बालकः पश्यन्नस्ति। पृष्ठसङ्ख्या 67 तकारान्त पुल्लिङ्गः मरुत् शब्दः। विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा मरुत् मरुतौ मरुतः। द्वितीया मरुतं मरुतौ मरुतः। तृतीया मरुता मरुद्भ्यां मरुद्भिः। चतुर्थी मरुते मरुद्भ्यां मरुद्भ्यः। पंचमी मरुतः मरुद्भ्यां मरुद्भ्यः। षष्ठी मरुतः मरुतोः मरुतां। सप्तमी मरुति मरुतोः मरुत्सु। संबोधनम् हे मरुत् हे मरुतौ हे मरुतः। नकारान्त पुल्लिङ्गः राजन् शब्दः। विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा राजा राजानौ राजानः। द्वितीया राजानं राजानौ राज्ञः। तृतीया राज्ञा राजभ्यां राजभिः। चतुर्थी राज्ञे राजभ्यां राजभ्यः। पंचमी राज्ञः राजभ्यां राजभ्यः। षष्ठी राज्ञः राज्ञोः राज्ञां। सप्तमी एकवचने रूपद्वयं भवति। राज्ञी राजनि। द्विवचने राज्ञोः बहुवचने
राजसु। संबोधनम् हे राजन्, हे राजानौ, हे राजानः। नकारान्त पुल्लिङ्गः आत्मन् शब्दः। विभक्तिः एकवचनं, द्विवचनं, बहुवचनं। प्रथमा आत्मा, आत्मानौ, आत्मानः। द्वितीया आत्मानम्, आत्मानौ, आत्मनः। तृतीया आत्मना, आत्मभ्याम्, आत्मभिः। चतुर्थी आत्मने, आत्मभ्याम्, आत्मभ्यः। पंचमी आत्मनः, आत्मभ्याम्, आत्मभ्यः। षष्ठी आत्मनः, आत्मनोः, आत्मनाम्। सप्तमी आत्मनि, आत्मनोः, आत्मसु। संबोधनम् हे आत्मन्, हे आत्मानौ, हे आत्मानः। सकारान्तः पुल्लिङ्गः विद्वस् शब्दः। विभक्तिः एकवचनं, द्विवचनं, बहुवचनं। प्रथमा विद्वान्, विद्वांसौ, विद्वांसः। द्वितीया विद्वांसं, विद्वांसौ, विदुषः। तृतीया विदुषा, विद्वद्भ्यां, विद्वद्भिः। चतुर्थी विदुषे, विद्वद्भ्यां, विद्वद्भ्यः। पंचमी विदुषः, विद्वद्भ्यां, विद्वद्भ्यः। षष्ठी विदुषः, विदुषो, विदुषाम्। सप्तमी विदुषि, विदुषोः, विद्वत्सु। संबोधनम् हे विद्वन्, हे विद्वांसौ, हे विद्वांसः। पृष्ठसङ्ख्या 68 शत्रुप्रत्ययान्तः पुल्लिङ्गः गच्छत् शब्दः। विभक्तिः एकवचनं, द्विवचनं, बहुवचनं। प्रथमा गच्छन्, गच्छन्तौ, गच्छन्तः। द्वितीया गच्छन्तं, गच्छन्तौ, गच्छतः। तृतीया गच्छता, गच्छद्भ्यां, गच्छद्भिः। चतुर्थी गच्छते, गच्छद्भ्यां, गच्छद्भ्यः। पंचमी गच्छतः, गच्छद्भ्यां, गच्छद्भ्यः। षष्ठी गच्छतः, गच्छतोः, गच्छताम्। सप्तमी गच्छति, गच्छतोः, गच्छत्सु। संबोधनम् हे गच्छत्, हे गच्छन्तौ, हे गच्छन्तः। शत्रुप्रत्ययान्तः स्त्रीलिङ्गः गच्छन्ति शब्दः। विभक्तिः एकवचनं, द्विवचनं, बहुवचनं। प्रथमा गच्छन्ति, गच्छन्तौ, गच्छन्त्यः। द्वितीया गच्छन्तिं, गच्छन्तौ, गच्छन्तिः। तृतीया गच्छन्त्या, गच्छन्तीभ्यां, गच्छन्तिभिः। चतुर्थी गच्छन्त्यै, गच्छन्तिभ्यां, गच्छन्तिभ्यः। पंचमी गच्छन्त्याः, गच्छन्तिभ्यां, गच्छन्तिभ्यः। षष्ठी गच्छन्त्याः, गच्छन्त्योः, गच्छन्तीनाम्। सप्तमी गच्छन्त्यां, गच्छन्त्योः, गच्छन्तीषु। संबोधनम् हे गच्छन्ति, हे गच्छन्त्यौ, हे गच्छन्त्यः। सर्वनाम शब्दरूपाणि। तकारान्तः पुल्लिङ्गः सर्वनामशब्दः भवत्। विभक्तिः एकवचनं, द्विवचनं, बहुवचनं। प्रथमा भवान्, भवन्तौ, भवन्तः। द्वितीया भवन्तं, भवन्तौ, भवतः। तृतीया भवता, भवद्भ्यां, भवद्भिः। चतुर्थी भवते, भवद्भ्यां, भवद्भ्यः। पंचमी भवतः, भवद्भ्यां, भवद्भ्यः। षष्ठी भवतः, भवतोः, भवताम्। सप्तमी भवति, भवतोः, भवत्सु। संबोधनम् हे भवत्, हे भवन्तौ, हे भवन्तः। इकारान्तः स्त्रीलिङ्गः सर्वनामशब्दः भवति। विभक्तिः एकवचनं, द्विवचनं, बहुवचनं। प्रथमा भवती, भवत्यौ, भवत्यः। द्वितीया भवतीं, भवत्यौ, भवतीः। तृतीया भवत्याः, भवतीभ्यां, भवतीभिः। चतुर्थी भवत्यैः, भवतीभ्यां, भवतीभ्यः। पंचमी भवत्याः, भवतीभ्यां, भवतीभ्यः। षष्ठी भवत्याः, भवत्योः, भवतीनाम्। सप्तमी भवत्याः, भवत्योः, भवतीषु। संबोधनम् हे भवति, हे भवत्यौ, हे भवत्यः।
पृष्ठसङ्ख्या 69 दकारान्त पुल्लिङ्गः सर्वनामशब्दः यद् विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथम यः यौ ये, द्वितीया यं यौ यान्, तृतीया येन याभ्यां यैः, चतुर्थी यस्मै याभ्यां येभ्यः, पंचमी यस्मात् याभ्यां येभ्यः, षष्ठी यस्य ययोः येषां, सप्तमी यस्मिन् ययोः येषु। दकारान्त स्त्रीलिङ्गः सर्वनाम शब्दः यत् विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथम या ये याः, द्वितीया यां ये याः, तृतीया यया याभ्यां याभिः, चतुर्थी यस्यै याभ्यां याभ्यः, पंचमी यस्याः याभ्यां याभ्यः, षष्ठी यस्याः ययोः यासां, सप्तमी यस्यां ययोः यासु। दकारान्त नपुंसकलिङ्गः सर्वनामशब्दः यद् विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथम यत् ये यानि, द्वितीया यत् ये यानि, तृतीया येन याभ्यां यैः, चतुर्थी यस्मै याभ्यां येभ्यः, पंचमी यस्मात् याभ्यां येभ्यः, षष्ठी यस्य ययोः येषां, सप्तमी यस्मिन् ययोः येषु। पृष्ठसङ्ख्या 70 मकारान्तः पुल्लिङ्गः सर्वनामशब्दः इदं विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथम अयम् इमौ इमे, द्वितीया इमम् इमौ इमान्, तृतीया अनेन आभ्याम् एभिः, चतुर्थी अस्मै आभ्याम् एभ्यः, पंचमी अस्मात् आभ्याम् एभ्यः, षष्ठी अस्य अनयोः एषां, सप्तमी अस्मिन् अनयोः एषु। मकारान्तः स्त्रीलिङ्गः सर्वनामशब्दः इदं विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथम इयम् इमे इमाः, द्वितीया इमाम् इमे इमाः, तृतीया अनया आभ्याम् आभिः, चतुर्थी अस्यै आभ्याम् आभ्यः, पंचमी अस्याः आभ्याम् आभ्यः, षष्ठी अस्याः अनयोः आसां, सप्तमी आस्यम् अनयोः आसु। मकारान्तः नपुंसकलिङ्गः सर्वनामशब्दः इदं विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथम इदम् इमे इमानि, द्वितीया इदम् इमे इमानि, तृतीया अनेन आभ्याम् एभिः, चतुर्थी अस्मै आभ्याम् एभ्यः, पंचमी अस्मात् आभ्याम् एभ्यः, षष्ठी अस्य अनयोः एषां, सप्तमी अस्मिन् अनयोः एषु इति सर्वनामशब्दाः। पृष्ठसङ्ख्या 71 अकारान्तः पुल्लिङ्गः कीदृशशब्दः विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथम कीदृशः कीदृशौ कीदृशाः, द्वितीया कीदृशं कीदृशौ कीदृशान्, तृतीया कीदृशेन कीदृशाभ्यां कीदृशैः, चतुर्थी कीदृशाय कीदृशाभ्यां कीदृशेभ्यः, पंचमी कीदृशात् कीदृशाभ्यां कीदृशेभ्यः, षष्ठी कीदृशस्य कीदृशयोः कीदृशानां, सप्तमी कीदृशे कीदृशयोः कीदृशेषु। संबोधनं कीदृश कीदृशौ कीदृशाः। इकारान्तः स्त्रीलिङ्गः कीदृशी शब्दः विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथम कीदृशी कीदृशौ कीदृश्यः, द्वितीया कीदृशीं कीदृशौ कीदृशीः, तृतीया कीदृश्या कीदृशीभ्यां कीदृशीभिः, चतुर्थी कीदृशै कीदृशीभ्यां कीदृशीभ्यः, पंचमी
कीदृश्याः कीदृशीभ्यां कीदृशीभ्यः। षष्ठी कीदृश्याः कीदृश्योः कीदृशीनां। सप्तमी कीदृश्यां कीदृश्योः कीदृशीषु। संबोधनं कीदृशी कीदृशौ कीदृश्यः। अकारान्त नपुंसकलिङ्गः कीदृशशब्दः। विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा कीदृशं कीदृशे कीदृशानि। द्वितीया कीदृशं कीदृशे कीदृशानि। तृतीया कीदृशेन कीदृशाभ्यां कीदृशैः। चतुर्थी कीदृशाय कीदृशाभ्यां कीदृशेभ्यः। पंचमी कीदृशात् कीदृशाभ्यां कीदृशेभ्यः। षष्ठी कीदृशस्य कीदृशयोः कीदृशानां। सप्तमी कीदृशे कीदृशयोः कीदृशेषु। संबोधनं कीदृश कीदृशे कीदृशानि। पृष्ठसंख्या 270 संख्यावाची शब्दरूपाणि। अकारान्तः नित्यैकवचनान्तः त्रिषु लिङ्गेषु एकशब्दः। विभक्तिः पुल्लिङ्गः स्त्रीलिङ्गः नपुंसकलिङ्गः। एकवचनं एकवचनं एकवचनं। प्रथमा पुल्लिङ्गे एकः स्त्रीलिङ्गे एका नपुंसकलिङ्गे एकं। द्वितीया पुल्लिङ्गे एकं स्त्रीलिङ्गे एकां नपुंसकलिङ्गे एकं। तृतीया पुल्लिङ्गे एकेन स्त्रीलिङ्गे एकया नपुंसकलिङ्गे एकेन। चतुर्थी पुल्लिङ्गे एकस्मै स्त्रीलिङ्गे एकस्यै नपुंसकलिङ्गे एकस्मै। पंचमी पुल्लिङ्गे एकस्मात् स्त्रीलिङ्गे एकस्याः नपुंसकलिङ्गे एकस्मात्। षष्ठी पुंलिङ्गे एकस्य स्त्रीलिङ्गे एकस्याः नपुंसकलिङ्गे एकस्य। सप्तमी एकस्मिन् पुल्लिङ्गे स्त्रीलिङ्गे एकस्यां नपुंसकलिङ्गे एकस्मिन्। इकारान्तः नित्यद्विवचनान्तः त्रिषु लिङ्गेषु द्विशब्दः। विभक्तिः पुल्लिङ्गः स्त्रीलिङ्गः नपुंसकलिङ्गः। द्विवचनं द्विवचनं द्विवचनं। प्रथमा पुल्लिङ्गे द्वौ स्त्रीलिङ्गे द्वे नपुंसकलिङ्गे द्वे। द्वितीया पुल्लिङ्गे द्वौ स्त्रीलिङ्गे द्वे नपुंसकलिङ्गे द्वे। तृतीया पुल्लिङ्गे द्वाभ्यां स्त्रीलिङ्गे द्वाभ्यां नपुंसकलिङ्गे द्वाभ्यां। चतुर्थी पुल्लिङ्गे द्वाभ्यां स्त्रीलिङ्गे द्वाभ्यां नपुंसकलिङ्गे द्वाभ्यां। पंचमी पुल्लिङ्गे द्वाभ्यां स्त्रीलिङ्गे द्वाभ्यां नपुंसकलिङ्गे द्वाभ्यां। षष्ठी पुल्लिङ्गे द्वयोः स्त्रीलिङ्गे द्वयोः नपुंसकलिङ्गे द्वयोः। सप्तमी पुल्लिङ्गे द्वयोः स्त्रीलिङ्गे द्वयोः नपुंसकलिङ्गे द्वयोः। नित्यबहुवचनान्तः त्रिषु लिङ्गेषु त्रिशब्दः। विभक्तिः पुल्लिङ्गः स्त्रीलिङ्गः नपुंसकलिङ्गः। विभक्तिः बहुवचनं बहुवचनं बहुवचनं। प्रथमा पुल्लिङ्गे त्रयः स्त्रीलिङ्गे तिस्रः नपुंसकलिङ्गे त्रीणि। द्वितीया पुंलिङ्गे त्रीन् स्त्रीलिङ्गे तिस्रः नपुंसकलिङ्गे त्रीणि। तृतीया पुंलिङ्गे त्रिभिः स्त्रीलिङ्गे तिस्रुभिः नपुंसकलिङ्गे त्रिभिः। चतुर्थी पुंलिङ्गे त्रिभ्यः स्त्रीलिङ्गे तिसृभ्यः नपुंसकलिङ्गे त्रिभ्यः। पंचमी पुंलिङ्गे त्रिभ्यः स्त्रीलिङ्गे तिसृभ्यः नपुंसकलिङ्गे त्रिभ्यः। षष्ठी पुंलिङ्गे त्रयाणां स्त्रीलिङ्गे तिसॄणां नपुंसकलिङ्गे त्रयाणां। सप्तमी पुंलिङ्गे त्रिषु स्त्रीलिङ्गे तिसृषु नपुंसकलिङ्गे त्रिषु। नित्यबहुवचनान्तः त्रिषु लिङ्गेषु चतुर्शब्दः। विभक्तिः पुंलिङ्गः स्त्रीलिङ्गः नपुंसकलिङ्गः। बहुवचनं
बहुवचनं बहुवचनं। प्रथमा पुंलिङ्गे चत्वारः, स्त्रीलिङ्गे चतस्रः, नपुंसकलिङ्गे चत्वारि। द्वितीया पुंलिङ्गे चतुरः, स्त्रीलिङ्गे चतस्रः, नपुंसकलिङ्गे चत्वारि। तृतीया पुंलिङ्गे चतुर्भिः, नपुंसकलिङ्गे चतस्रुभिः, नपुंसकलिङ्गे चतुर्भिः। चतुर्थी पुंलिङ्गे चतुर्भ्यः, स्त्रीलिङ्गे चतस्रुभ्यः, नपुंसकलिङ्गे चतुर्भ्यः। पंचमी पुंलिङ्गे चतुर्भ्यः, स्त्रीलिङ्गे चतस्रुभ्यः, नपुंसकलिङ्गे चतुर्भ्यः। षष्ठी पुंलिङ्गे चतुर्णां, स्त्रीलिङ्गे चतस्रुणां, नपुंसकलिङ्गे चतुर्णां। सप्तमी पुंलिङ्गे चतुर्षु, स्त्रीलिङ्गे चतस्रुषु, नपुंसकलिङ्गे चतुर्षु। इति शब्दरूपाणि। शृण्वन्तः आसन् अष्टकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकं। वाचनस्वरः प्रसीदरञ्जनमेहरः। ध्वन्याङ्कनम् एकान्तवसिष्ठः। निर्माणसहयोगः सुरेन्द्रकुमारः। निर्देशनं तथा निर्माणं विमलेशचौधरी। एवं च प्रस्तुतिः CIET NCERT नवदेहली भारतम्।